शुक्लांबरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनं सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यतन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावत् वयन्तु स्थिरतर मनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्वै यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वाद्यदच्छादितपर सुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्य खलु विमलतरं सत्त्वमाहुस्तदात्मा। कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्वरूपं सत्वं धृत्वा तदासि स्वमहिम विभवा कुण्ठ वैकुण्ठरूपं तत्ते प्रत्यग्रगाराधर ललितकला यावली केलिकारं लावण्यस्यैकसारं सुकृति जनदृशां पूर्णपुण्यावतारं लक्ष्मी निःशङ्कलीला निलयनमृतं स्यन्द सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवखेदावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेत् जीवः कथौ वा मधुरतरमिदं त्वद्वपुष्टिद्रसाद्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानप्यार्तान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थ्युव्रजोऽयम् कारुण्यात् काममन्यं
तदति खलु परे स्वात्मतदस्त्वौ विशेषात् ऐश्वर्याधीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्याः त्वञ्चात्मा राम ये वेत्यतुलगुणगणाधार त्वञ्चात्मा राम ये वेत्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अंगा सदा श्रीरखिल विदसि न क्वापि ते संगवाता तद्वातागारवासिन्मुरहर भगवत् शब्द मुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनं सूर्यस्पर्धि किरीटमूर्ध्वतिलक प्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रमाद्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगम् कण्डोज्ज्वलत्कौस्तुभम् त्वद्रूपौ वनमाल्यहार पटल श्रीवत्सदीप्तं भजे केयूराङ्गद कङ्कणोत्तममहारत्नाङ्कुलि याङ्कित श्रीमद्बाहु चतुष्क सङ्गद गदा शङ्खारि पङ्गेरुहा काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकम् पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्या बत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयाद चापलबलात् चापल्यवातोदभूत् लक्ष्मीस्तावकरामनीयककृतैवेयं परेष्वस्तिरेत्यस्मिन्नन्यदति प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणान् कीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्ताव दत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्द सन्दोहनं त्वद्रूपं परचिद्रसायन नमयं चेतोहरं शृण्वतां सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्द मूर्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्म ज्ञानमयादृशो ततमरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्य रमावल्लभ निष्कामन्नियतस्वधर्मचरणं यत्कर्म योगाभिधम् तद्दूरेत्यपलय्यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वै व्यक्ततया
सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान् याचर्य निर्यन्मलाः बोधे भक्तिपते तवाप्युचितम चितता मायान्ति किं तावता क्लिष्ट्वा तर्कपते परन्तव वपुर्ब्रह्माख्य मन्ये पुनः चित्ताद्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथा रसामृतजरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी मक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पद प्रेम प्रौढिरसार्द्रता धृततरम् वातालयाधीश्वर नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरण सेव रसभरे यनासक्तं चित्तं भवति बत विष्णो गुरुदयाम् भवत्पादाम्भोजस्मरण रसिको नाम निवहान् अहङ्गायं कायं गुहजन विभत्स्यामि विजने कृपा ते जाता चेत् किमिव नहि लभ्यन्तनुभृताम् मदीय क्लेशोऽप्रशमन दशा नाम कियती न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखं गतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरण विरुजो नारदमुखाः चरन्तीश स्वैरं सतत परिनिर्भात परचित् सदानन्दात्वैतं प्रसरत् परिमग्नाः किमपरम् भवद्भक्तिस्फीत भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचः भवेन्मिथ्या रथ्या पुरुषवचनप्रायमखिलं भवद्भक्तिस्तावत् प्रमुखमधुर त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे गुरुचरणयुग्मन् धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्या लोके नयनमतते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूतादिव्याधि प्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रो माञ्चो गलित बहु हर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीशत्वयि खलु परा चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरद गद भारं प्रशमयन्
भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधार्थ प्रलपितः पुरः क्लिप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्तिर्व्यक्तं नतिनुति निषेवा विरचयन् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यता मम कुरुष्व तावतीं कल्यते भवतुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिभिर्यमैराप्लवादि नियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजात्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत् यास्महे भवतुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारयेम दिशना मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयव भेदसुन्दरं त्वद्वपुश्चुचिर शीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् इत्थमभ्यसन निर्भरोल्लस त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रय रुन्नयत्यजशुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरबलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोत्तमहरालये यदा शेषवक्त्रदहनोष्मनाद्यते ईयते भवतु पाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदे त्ववा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलत् यो महत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशन्सुखि याति ते पदमनावृतौ विभो अच्छिरादिगतिमीदृशी व्रजन् विच्युदिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनं व्यक्ताव्यक्तमिदन्न किञ्चित् अभवत् प्राकृतप्रक्षये
मायाया गुणसाम्यरुद्धविकृतौ त्वय्या गतायालयम् नो मृत्युश्च तदा मृदञ्च समभून्नान्को न रात्रे स्थितिः तत्रैकस्त्वमशिष्यताखिल परानन्द प्रकाशात्मना कालः कर्म गुणाश्च जीव निवहाः विश्वञ्च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः तेषान्नैव वदन्त्य सत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशाम् भूयो भवेत् सम्भवः एवञ्च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिका विभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् वेदैः साम्प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् खल्वसौ सम्पुष्टन् त्रिगुणैस्तमोक्तिबहुलम् विष्णो भवत्प्रेरणात् सोऽहञ्च त्रिगुणक्रमात्रिविधता मासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदृशा वार्तार्कपाश्यस्विनः वह्नीन्द्राच्युतमित्रकान् विदुविदि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्छान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्ताम सांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योम ततः ससर्जित विभो स्पर्शन् ततो मारुतम् तस्माद्रूपमतो महोत्तचरसं तोयञ्च गन्धं मही एवं माधव पूर्वकलना ताद्याद्यद्धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तदेन्द्रियगणा देवाश्च जाताः पृथक् मोक्षे कुर्भुवनाण्डनिर्मितिविदौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगणस्तत्त्वान्य मूल्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डौ व्यदाः अण्डन् तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्बिन्दन्न कृताश्चतुर्दश जगत् रूपौ विराडाह्वयम् साहस्रैकरपादमूर्धनिवहै निःशेष जीवात्मकः निर्बातोऽसि मरुत्पुराधिपसमाम् त्रायस्व सर्वामयात् नारायणाखिल गुरो भगवन् नमस्ते
नारायणाखिल गुरो भगवन् नमस्ते। अथ षष्ठं दशकं विराट्देहस्य जगदात्मत्ववर्णनम्। एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति। पादोद्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन्। जङ्गे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे। क्षोणीतलं जगनमम्बरमङ्गनोभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे। ग्रीवामहस्तव मुखं च जनस्तपस्तु हालं शिरस्तव समस्तमयस्य सत्यम्। एवं जगन्मयतनु जगदाश्रितैरप्यन्नै निर्बद्धवपुषे भगवन् नमस्ते। त्वद्ब्रह्मरुन्द पदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः। उल्लासि चिल्लियुगलन् द्रुहिणस्य गेहम् पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे। निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलन् तव नासिके द्वे। लोभद्रपे च भगवन्नदरोत्तरोष्टौ तारागणाश्च दशनाशमनश्च दंष्ट्रा। मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः। सिद्धादयस्वरगण मुखरन्ध्रमग्निः देवाभुजास्तनयुगन् तव धर्मदेवः। पृष्टन् स्वधर्म इह देव पृष्टन् त्वद्धर्म इह देव मनः सुधांशुः। अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये। क्षेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते। हृत्युष्टैर्सैन्धवमुखा गमनन्तु कालक। विप्रादिवर्णभवनौ वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुधे ते। संसारचक्रमयि चक्रधरः क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः। नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदौ वपुरनिर्वचन वचनीयमीश। ईदृग्जगन्मय वपुस्तव कर्मभाजा कर्मावसानसमये स्मरणीयमाहुः। तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिपनमोऽस्तु निरुन्धिरोगान्। नारायणाखिलगुरो भगवन् नमस्ते। नारायणाखिलगुरो भगवन् नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च। एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि दाता स्वयं। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकार विकसन्नाना सिसृक्षारसः। सोऽयं विश्वविसर्गदत्त हृदयः सम्पश्यमानः स्वयं बोधं कल्पनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान्। तावत्त्वं जगतां पथे तपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रव श्रुतिसुखां। कुर्वंस्तपः प्रेरणां कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु दीक्ष्य किमप्यनीक्षितवता
वाक्यार्थमुत्पश्यत दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकः क्रोध विमोह साध्वसमुख भावासु दूरं गताः सान्द्रानन्दजरी च यत्र परम ज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन् नाम चतुर्भुजा हरिमणिश्यामावदात् तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विदोन्नतपदा दिव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जयेत् नाना दिव्यवधूजनै बिभृता विद्युल्लता तुल्यया विश्वोन्मादन कृद्य गात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुज सौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाकृति श्रीवत्साङ्गितमातकौस्तुभमणिच्छायारुण कारणं विश्वेशान्तव रूपमैक्षत विधिस्तत्ते विभो भातुने कालाम्बोधकलाय कोमलरुचि चक्रेण चक्रन् दिशाम् आवृण्वानमुदारमन्दहसितस्यन्द प्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमत् भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संवृत सम्भ्रमः कमल भूस्त्वपादपातोरुहे हर्षावेशवशौ वधो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैत भवत्स्वरूप परमित्य चष्टतन्त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधि बिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयस्य भगवन्नुल्लास योल्लागताम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुख कृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्प जनुषाञ्च परायुषान्तु सुप्तप्रबोधन समास्ति तदापि सृष्टिः पञ्चाशशब्दमधुना स्वयोर्धरूपम् एकं परार्धमति प्रत्यहि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन्
पश्चाद्दिनावतरणे च भवद्विलासिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलीये जगन्ति छद्वज्जठरं समीयुः तदेदमे कार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवनेश्मशेषे आनन्दसान्द्रानुभवस्वरूपक स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिप्रथमप्रबुद्धा प्राबोधय त्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेष्वसूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तदात दृष्टिम् ततस्वदीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूप मुकुलायमानम् तदेदतम्बोरुहकुड्मलन्ते कलेबरातोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिद्वान्तमलन्यकृतत् सम्पुल्लपत्रे नितराविचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासि स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालय वास विष्णो नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनं स्थितः स कमलोद्भवस्तव हि नाभिपङ्गेरुहे कुतस्त्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगात् विगसदष्टदृष्ट्यम्बुजां महार्णवविगूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् स एष कमलोदरे महति निस्सहायोऽह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राद्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन् एकाग्रधीः समाधिबलमादते भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनि सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टदीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूर युग्मनिस्फुरितमेकलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्टया दृशोः
कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिण वर्णितस्वगुणभं हिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विदे भवद्वकिल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमाददा मुदितचेतसौ वेदसं शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मदिबलं च पूर्वादिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपार्थसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रवृते प्रजानिर्मितौ तथाविध कृपाबरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुतयोक्षितैरीक्षितैः नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ दशमं दशकं सृष्टिवैविध्यवर्णनं वैकुण्ठवर्धितबलोत्त भवत्प्रसाद अम्बोजयोनिजश्रुत किल जीवदेहान् सास्नूनि भूरुकमयानि तथातिरष्टाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मिमतिरागविकोप भीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दाम तामस पदार्थ विधानदूनक तेने त्वदीय चरण स्मरणौ विशुद्ध्यै तावत् ससज्ज मनसा सनकं सनन्तं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिक जगृपुर्नवाणीम् तावत् प्रकोपमुदितं प्रदिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च काभिरिञ्चेद्यादौ रुरोध किल तेन रुद्रनामा एकादश वयतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा धावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तं रुद्राभिसृष्ट भयदाकृति रुद्रसङ्ग सम्पूर्यमान भुवनत्रय भीतचेताः मामा प्रजासृज तपश्चर मङ्गलायेत्याचष्ट तं कमलभूर्भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः क्रतुमुनिः पुलकः पुलस्त्यः अङ्गादजायत भृगश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकान् विसृजन्नक कर्मदञ्च कर्दमञ्च वाणी विदाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्ष मुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजानन गणान् चतुरान्ननोऽसौ पुत्रेषु तेषु विनिधाय सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुज माश्रितोऽभूत् जानन्नुपायमत देहमजोऽपि विभज्य स्त्रीपुंसभावमभजन् मनुतद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयं स्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ एकादशं दशकं
सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयः काननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वरः प्रापुरतीतकक्ष्याः भवति दिक्षून् भवनौ विविक्षून् द्वस्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ स्तौ हरिस्मृतिर्नोस्त्विधि नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्याकृपण्यगाधीः त्वदीयभृत्यावत काश्यपातौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्या समुत्पादनकष्टचेष्टौ यमौ च लोकस्य विवान्यौ हिरण्यपूर्वः कशिपुः किलैकः पुरो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथ मशेषलोकं रुषान्यरुन्धा निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार गर्वात् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वां भक्तैकदृश्यस्य कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्गरणवर्णनं च स्वायम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् षष्ठारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मह्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगव्यचिन्ती हा विभो जलमहन् न्यपिबं पुरस्तात् अद्यापि मज्जति महि किमहं करोमि इत्थं त्वदङ्घ्रि युगलं शरणय्यतोऽस्य नासापुटात् समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सह सूनुभिस्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेत् तजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगज्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुर्भवन्तम्
तत्स्तोत्रहर्षुलं मनः परिणद्य भूयः तोयाशयौ मूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्र विधूतरोमा प्रोक्षिप्त बालधिरवाङ्मुख घोरगोनः तूर्णप्रदीन जलदः परिगूर्ण दक्षिणा स्तोतॄन्मुनीन् शिशिरयन् नवथेरि तत्त्वम् अन्तर्जलन् तदनु सङ्कुल नक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमती मगवेशयस्त्वं दृष्ट्वा स दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूट किटिर्बिभो त्वम् आपातुकान् विगणय्य सुरारिखेतान् दंशाङ्कुरेण वसुधा मददा सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवादिक पीवरात्मा उद्धूत घोर सलिलात् जलदेरुदञ्चन् क्रीडावराहवपुरीश्वरः पाहि रोगात् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ त्रयोदशं दशकं हिरण्याक्षवदवर्णनं हिरण्याक्षं तावत् वरद भवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घा परिमिते भवत्पक्तो गत्वा कपटपडुति नारदमुनिः शनैरुचे नन्दन् धनुजमभिनिन्दं स्तव बलं समायावी विष्णु हरति भवदीया वसुमती प्रभो कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाभिधि समुनिना दर्शितपथः भवन्तं सम्प्राप्तधरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुदमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोदावादाय प्रसवमुदयुक्ता मृदविदौ गदापानौ दैत्ये त्वमपि हि गृहीतोन्नतगतः नियुद्धेन क्रीडन् घटघटरवोत्कुष्ठवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्त्यातः प्रथममिति दात्रा जगदिशे गदोन्मर्दे तस्मिन् स्तव खलु गदायान् तिथिभुवः गदादातात् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि तदा नोरुचिषे ततः शूलं कालप्रति मरुषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदुतं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन् मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विदुते ततो मायाचक्रे विदत गणरोषान्धमनसं गरिष्ठाभिर्मुष्टि प्रहृतिभिरविघ्नन्तमसुरं स्वपादाङ्कुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं
तव चरणपात प्रमथितः गलद्रक्तो वक्त्रात् अपददृशिभिश्लाघितगतिः तदा त्वामुद्दाम प्रमदभरविद्योदिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरस्तनुं त्वचिच्छन्दो रोमस्वपि कुश गणश्चक्षुषि धृतं चतुर्होतारोग्रौ सुगपि वदने चोदरयिडा गृहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवन मुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्दशं दशकं कपिलोपाख्यानं समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्तां मयुतं समसिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दममागतिप्रदीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्शन निर्वृतोऽपि तस्यां दृढशुश्रूषणया तदौ प्रसादं स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपतेषु देवपूज्या शतवर्षमतव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्तः हितकृत्वज्जननोत्सुकोऽन्यवासीत् निजभर्तृगिराभवन्निषेव निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितन् त्वं परिपाहि मां गतौघात् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशः मतिरिह गुणसक्ता बन्धकृत्येष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु सत्यम्
महतनुगमलभ्य भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूता यपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते संप्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौ गैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यान् तद्गुणांस्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपातैरासनाद्यैर्मदङ्गम् गरुडसमधिरूढन् दिव्यभूषायुधाङ्कम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोगप्रत्यचित्तानुवृत्तिः भवति परमभक्तिः साहि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशदिः गृहसक्तो यातनामय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतिति काले दक्षिणाद्वोपगामी मयि निहितमकाम कर्म तु दःपतार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादस्त्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।